स्वकीयां श्रद्धाञ्जलिम् अर्पयतु वचोभिः। समुपस्थिताः सुधीयः, यो दिने अयं महान् दुःखदः दुस्संवादः प्राप्तः यत् रमाकान्तशुक्लवर्याः विहाय अस्मान् दिवङ्गताः। संस्कृतजगति अयं महान् वज्रपातः। सहसा चित्तं नैव विश्वसिति स्म। रमाकान्तशुक्लवर्याः विहाय अस्मान् दिवङ्गमिष्यन्ति इति कदापि कल्पना नैव कृता आसीत्, इति कदापि नैव चिन्तितम्। तेषां कृते श्रद्धाञ्जलिसभा आयोजनीया स्यात् इति कदापि विचारः नैव मनसि आगतः। ते सदैव अस्माकं मध्ये स्थास्यन्ति। तेषां तादृशः स्नेहः, तादृशं सान्निध्यं सर्वैरस्माभिः तथा प्राप्तं। यस्य सन्निधौ ते आगतवन्तः तां च ते आत्मीयत्वेन अङ्गीकृतवन्तः इति तादृशी प्रकृतिः तेषां। विरला एव तादृशी प्रकृतिः केषुचित् भवति विरलेषु जनेषु। संस्कृतजगतः कश्चन वटवृक्षः धराशायी जातः, यस्य आश्रये नानापादपाः, नानाक्षुपाः, नानालताः सुखं पुष्यन्ति स्म, पुष्पिताः पल्लविताश्च भवन्ति स्म। तेषां मूर्तिः सदा स्मर्यते, प्रातः स्मरणीयाः ते सन्ति। स्मरणमपि तेषां चित्तं पावयति। वाचा शुक्लः, वस्त्रैः शुक्लतरः, मनसा सदैव धवलः शुभ्रः, एतादृशः शुक्लवर्यः। सर्वशुक्ला इति तेषां कृते तेषां ईमेल् ID एव आसीत् इति तेषां सिग्नेचर् वर्तते। सर्वशुक्ला, सर्वथा शुक्लाः ते सन्ति। सर्वशुक्ला सरस्वती इति एतादृशाः सरस्वती स्वरूपाः ते अस्माकं मध्ये आसन्। संस्कृतनाटकानां महाकाव्यानां वा नायकेषु केन रमाकान्तशुक्लवर्याः उपमीयन्ताम् इति यदा चिन्तयामि तदा क्वचित् मृच्छकटिकस्य चारुदत्तः स्मरणम् आयाति। यद्यपि चारुदत्तः दरिद्रः, ते तु समृद्धिमन्तः। चारुदत्तेव किन्तु स्वकीयां समृद्धिं ते सदैव वितरन्ति। दीनेषु दुःखितेषु ते वितरन्ति, दरिद्रछात्रेषु ते वितरन्ति। देहल्यां तेषां शिष्यवर्गः अहं पश्यामि, साक्षात् पश्यामि, के प्राध्यापकाः तैः निर्मिताः, तेषां मण्डली देहल्यां तथा आसीत्। तान् सर्वे श्रयन्ते स्म इति मया साक्षात् दृष्टं। चारुदत्तस्य वर्णनं कृतं शूद्रकेन। तत् कदाचित् घटयितुं शक्यते रमाकान्तशुक्लस्य व्यक्तित्वे। दीनानां कल्पवृक्षः, सगुणफलनतः, सज्जनानां कुटुम्बी, आदर्शः शिक्षितानां सुचरितनिकषः, शीलवेला समुद्रः, सत्कर्ता नावमन्ता, पुरुषगुणनिधेः दक्षिणोदारसत्त्वो, यो ह्येकः श्लाघ्यो जीवत्यधिकगुणतया श्रीरमाकान्तशुक्लः इति मया किञ्चित् परिवर्त्य चारुदत्तवर्णनं तेषु घटयितुं शक्यते इति चिन्तयामि। तथापि महान् विशेषः वर्तते रमाकान्तशुक्लस्य चारुदत्तस्य च। चारुदत्तस्य सार्थः प्रचलति। असौ सार्थवाहः वर्तते। कथं वाणिज्यं करोति, कथं कुत्र तस्य सार्थः प्रचलति इति न ज्ञायते। किन्तु रमाकान्तशुक्लस्य सार्थः समग्रे भारते वर्तते। समग्रेपि जम्बूद्वीपे, कश्मीरात्, केरलात्, गौडदेशात्, राजस्थानात् तेषां संस्कृतसार्थः वर्तते। सर्वत्र तेषाम् अनुयायिनः सन्ति, युवानः सन्ति, समवयस्काः सन्ति, मित्राणि सन्ति। एतादृशः तेषां सार्थः वर्तते। ते अद्वितीयाः सार्थवाः सन्ति, संस्कृतसार्थवाः ते आसन्। आनन्दमूर्तयः अभवन् रमाकान्तशुक्लवर्याः। सदैव प्रफुल्लहृदयाः मया दृष्टाः, कदापि विषादमग्नाः नैव दृष्टाः। सदैव स्मितं ननर्त तेषाम् ओष्ठयोरुपरि, मधुरं स्मितं नृत्यति स्म। विनोदगर्भिता, क्वचित् व्यङ्ग्यमयी वाणी, अत्यन्तमेव हृदयं विशन्ति तेषां वाणी एतादृशी आसीत्। विस्मापयन्ति स्म अस्माकं चेतांसि स्वभावदूकतया, स्वप्रागल्भ्येन, स्ववैचक्षण्येन, वैलक्षण्येन। कतिवारं तैः अस्माकं हृदयानि गुद्गुदायितानि इति न जाने। स्मृतयो रोमन्थनं कुर्वन्ति चित्तभूमौ यदा यदा स्मर्यते रमाकान्तशुक्लवर्याणां साहचर्यं,
अट्टहासं कुर्वाणः प्रायशः मया न ते दृष्टाः स्मितं सदैव तेषां गोष्ठयो लीलां करोति किन्तु तेषां वचांसि श्रावं श्रावं अन्ये अट्टहसन्ति इति तु गोष्ठीषु बहुधा भवन्ति स्म। सेवानिवृत्तास्ते सञ्जाताः प्रायशः कतिचन मासानि ते विश्रान्ताः, किञ्चित् उदासीनाः अभवन्, किञ्चित् विषण्णाः कदाचित् अभवन्। एकदा ते संस्थानं समागताः, अहं कुलपतिः आसम्। तेषां वचनशैली कीदृशी आसीत्? डॉक्टर साहब मम नेत्रे सम्यक् कार्यं कुरुतः, अहं विना उपनेत्रं पठितुं शक्नोमि, मम दन्ताः सम्यक् कार्यं कुर्वन्ति, अहं सम्यक् चर्वितुं शक्नोमि, अहं पद्भ्यां सम्यक् गन्तुं शक्नोमि, आवागमनं करोमि। भवान् अत्र आसन्द्याम् उपविष्टः, भवान् कार्यं करोति, बहु कार्यं करोति, मह्यं किमपि कार्यं किमर्थं न दीयते भवद्भिः? डॉक्टर साहब मेरी आंखें ठीक से काम करती हैं, बिना चश्मे के मैं पढ़ लेता हूँ, मेरे दांत सारे के सारे साबित हैं, मैं खूब आता जाता हूँ, आप यहाँ बैठे हुए मुझे आप कोई काम क्यों नहीं दे देते हैं? इति तैः कथितम्। एतादृशी तेषां शैली। मया तस्मिन्नेव दिने शोधयोजना निर्मिता। शुक्ला मुखर्जी आहूय उक्ता यद् आधुनिकसंस्कृतसाहित्यस्य यायाः पत्रिकाः ऊनविंशशतके विंशशतके च निस्सारिताः तेषां बिब्लियोग्राफी भवेत्। महान् प्रकल्पः अयम्। रमाकान्तशुक्लः आमन्त्रणीयः, अयं तत्र आसन्द्याम् उपविष्टः स्यात्, प्रकल्पं च चालयेत्। एकं जनं युवानं तस्य सान्निध्ये स्थापयामः। अजय मिश्र महोदयं तस्य सान्निध्ये अहं स्थापितवान्। तदानीं मया दृष्टं यत् अजय मिश्रः तैः कथम् आत्मसात् कृतः। तस्य अजय मिश्रस्य चेतना तेषां चेतनायां, तेषां च चेतना तस्य चेतनायां, बहु तेन शिक्षितम्। अजय मिश्रस्य निर्माणं तैः कृतम्। एकस्मिन्नेव वर्षे महत्कार्यं तैः कृतम्। 5 विराट् खण्डेषु तैः आधुनिकसंस्कृतपत्रिकाणां बिब्लियोग्राफी निर्मिता। स्वयमेव मुद्रणं कारितं। ते च खण्डाः तत्र गुवाहाट्यां समायोजिते प्राच्यविद्यासम्मेलने लोकार्पणमपि गताः। अनन्तरं मम कार्यकालः समाप्तः अभवत्। अन्तिमः वर्षः कदाचित् सः मम कार्यकालस्य आसीत्। 5 खण्डाः तेषां 10 किलो 15 किलो मात्रं वा भारः स्यात्। भवतां कृते अयं ग्रन्थः मया निर्मितः, भवद्भ्यः अयं समर्पितः, भवतां कृते यत्र वैदेशिकाणां शुभकामनाः सन्ति ताः सर्वाः मया प्रकाशिताः, अनन्तरं च बिब्लियोग्राफी प्रकाशिता। अस्य प्रथमखण्डस्तु भवतां कृते एव समर्पितः, किन्तु अत्र भवद्भ्यो नैव दास्यामि। महान् भारः वर्तते, भवान् कथं नेष्यति? अहं नेष्यामि, देहल्यां दास्यामि। यदा यदा ते मिलन्ति स्म तदा तदा ते कथयन्ति स्म, डॉक्टर साहब आपको 5 खंड आपके ग्रंथ के देना है, आप घर आइए तो मैं दे दूंगा। सः अवसरः मया न लब्धः। महान् तत्र मनसि क्षतिः अनुभूयते। अभिनवशुक्लवर्यः तेषां योग्याः आत्मजाः अत्र मन्ये आसन्। ते खण्डाः तत्र स्युः। वर्खेडी महोदयः अत्र सन्ति। कथञ्चित् महत् कार्यं तैः यत् कृतं, ते न केवलं सुकवयः किन्तु विद्वांसः, अत्यन्तमेव प्रौढाः विद्वांसः। संस्कृतं प्रति संस्कृते तेषाम् अनन्यसामान्यः अधिकारः। शास्त्रीयाः पंडिताः। ब्रह्मानन्दशुक्लस्य तादृशस्य शताब्दीपुरुषस्य ते आत्मजाः। तेषां सर्वेपि अनुजाः अग्रजाः योग्याः पंडिताः सन्ति। पंडितपरिवारे जनिं लब्धवन्तः। हिन्दीभाषायाः प्राध्यापकाः अभूवन् इति तु अन्या कथा। बच्चूलाल अवस्थीवर्याः अपि हिन्दीभाषायाः प्राध्यापकाः आसन्, किन्तु ते शताब्दीपुरुषाः सन्ति संस्कृतजगति। तादृशाः एव शताब्दीपुरुषाः आसन् रमाकान्त शुक्लमहोदयाः। तेषां रिकार्डिङ्ग् भवेत् इति मया चिन्तितं। मया कार्यद्वयं तत्र कृतम्। इदानीं तत् कार्यद्वयं तत्र क्वचित् निक्षिप्तं वर्तते। श्रीनिवासरथमहोदयानां CD निर्मापिता। कियान् मधुरस्तेषां कण्ठः। प्रायशाणि सर्वाणि मुख्यानि गीतानि तैः तत्र तस्मिन् CD मध्ये स्थापितानि। सा अस्माभिः विक्रीता, प्रचारमपि नीता। परस्तात् तु नैव उद्घाट्यते स्म, यतोहि तत्र अपडेट् तथा न कृता। सङ्गणक यन्त्राणि तत्र प्राचीनानि जातानि, किन्तु सा CD आसीत्। एषां दुर्लभकाव्यगीतानि मया CD मध्ये निर्माप्य लोकार्पणं नीतानि। वीरगाथा कालस्य हिंदी साहित्यस्य समग्रेऽपि विश्वे तादृशं गानं कर्तुं कोऽपि नैव पारयति इति तु निश्चितम्।
पृथ्वीराजरासो तेषां शोधकार्यमेव आसीत्। पृथ्वीराजरासो महान् ग्रन्थः, रामायणवत् विशालकायः ग्रन्थः। बहवः अंशाः तस्य ग्रन्थस्य तैः स्मर्यन्ते, अत्यन्तं ओजस्वी स्वरेण गायन्ति। तेषां CD मया तत्र निर्मापितः। यदा निर्मापिता तदा अहं शृणोमि स्म, अन्ये जनाः शृण्वन्ति स्म। इदानीं क्व गतात् इति सर्वं तत्र विस्मृतिकुक्षौ निक्षिप्यते। तस्य उद्धारः करणीयः। अभिनव शुक्लः अत्र वर्तते, वर्खेडी महोदयः अत्र सन्ति। इदानीं तेषां स्मृतिः कथं चिरस्थायिनी भवेत्। केनचित् विदुषा कथितं यत् तेषां स्मृतौ, कदाचित् भगीरथी नन्देन कथितं यत् तेषां स्मृतौ प्रतिवर्षं कविसम्मेलनम् आयोजिष्यते, नैव संशीतिः। भास्कराचार्य त्रिपाठिनः दिवङ्गताः, तेषां स्मृतौ कविभास्करी इति शीर्षकेण प्रतिवर्षं संस्थानं कविसम्मेलनम् आयोजिष्यति। 4 वर्षेषु यावत् प्रभृति अहं तत्र आसं तावत्सु वर्षेषु कविभास्करी आयोजिता। तस्यां पठितानि काव्यानि पुस्तकाकारेण विमोचितानि। कविभास्कर्याः 4 खण्डाः मम सविधे सन्ति स्म। सा परंपरा इदानीं त्रुटिता। अस्माभिः परंपरा स्थाप्येत, किन्तु अविच्छिन्नतया कथं परंपरायाः निर्वाहः क्रियेत यथा शुक्लमहोदयाः कुर्वन्ति स्म। तैः पण्डितराज जगन्नाथ महोत्सवः देहल्यां भवेत् इति सङ्कल्पः कृतः। प्रतिवर्षम् अविच्छिन्नतया ते पण्डितराज जगन्नाथ महोत्सवम् आयोजयन्ति। 50,000 रूप्यकाणि पण्डितराज जगन्नाथ पुरस्कार रूपेण कस्मैचित् विदुषे ददति। मयापि सः पुरस्कारः प्राप्तः। एतादृशी तेषाम् उदारता के तैः नैव उपकृताः इति। यथा ते कवयः तथैव ते साहित्यालोचकाः विद्वांसः आसन्। कारयित्री प्रतिभा, भावयित्री च प्रतिभा, उभे अपि समं तेषां व्यक्तित्वे विलसतः स्म। कालिदासस्य श्लोकः राजशेखरेण काव्यमीमांसायाम् उद्धृतः। कश्चिद् वाचो रचयितुमलं श्रोतुमेवापरस्तां, कल्याणी ते मतिरुभयथा विस्मयं नस्तनोति। केचन केवलं वाचा रचयितुं प्रभवन्ति, केचन श्रोतुं प्रभवन्ति। श्रवणे मननं निधिध्यासनं सर्वम् अपि गतार्थी भवति। केचित् श्रवणं जानन्ति, केचित् रचनं जानन्ति। कल्याणी ते मतिरुभयथा विस्मयं नस्तनोति। न एकस्मिन् अतिशयवतां सन्निपातो गुणानाम् एकः सूते कनकमुपलस्तत्परीक्षा क्षमोऽन्यः। एकः उपलः कनकं सूते, अन्यच्च तत्परीक्षा क्षमो भवति। एकस्मिन् उपले कनक निर्माण क्षमता, कनक निकष क्षमता इति उभयमपि भवेत् इति एतादृशी क्षमता आसीत् रमाकान्त शुक्ल महोदयेषु। किं कथयामि। अहं यथा जाने नवसप्तत्युत्तर ऊनविंशततमात् वर्षात् 1979 तमात् वर्षात् तैः अर्वाचीनसंस्कृतं निस्सारितं। तदा सागरे मम गुरवः रामजी उपाध्यायवर्याः आसन्। ते आधुनिकसंस्कृतसाहित्यं प्रति अत्यन्तमेव समर्पिताः। तैः एकदा अहम् आहूय कथितः यत् केनचित् विदुषा देहलीतः अर्वाचीनसाहित्यम् इति अर्वाचीनसंस्कृतसाहित्यम् इति पत्रिका निस्सारिता। पश्य, अस्माकम् अर्वाचीनसंस्कृतसाहित्यस्य अभियानः सः देहलीमपि सम्प्राप्तः। तदा मया ज्ञातं यत् कश्चन रमाकान्तशुक्लवर्यः वर्तते देहल्यां। सः आधुनिकसंस्कृतसाहित्यस्य पुनरुद्धाराय, पुनरुन्मेषाय तथा कार्यं करोति। तथा प्रभृति आधुनिक अर्वाचीनसंस्कृतं मया पठ्यते। मम रचनाः तैः प्रकाशिताः, मम पुस्तकं तैः प्रकाशितम्। अत्यन्तमेव उदारतया तैः संस्कृतिः इति काव्यसङ्कलनं तन्माध्यमेन तैः प्रकाशितं। केशवचन्द्रदास सदृशाः अनेके युवानः रचनाकाराः तैः मञ्चं दापिताः बहवः सन्ति, ये अर्वाचीनसंस्कृतमञ्चेन संस्कृतजगति आविर्भूताः, प्रतिष्ठिताः अभवन्। एतादृशी तेषाम् उदारा व्यापिका च दृष्टिः आसीत्। अस्माभिः संस्कृतसाहित्यस्य इतिहासः लिख्यते, पुनर्लिख्यते। ममापि संस्कृतसाहित्यस्य अभिनवः समग्रः इतिहासः प्रकाशितः। कलानाथशास्त्रिणां कार्यं वर्तते, आचार्य राजेन्द्रमिश्रमहोदयानां तत्र कार्यं वर्तते। अस्माभिः संस्कृतपत्रिकारितायाः इतिहासः यदा विचार्यते तदा तत्र युगत्रयम् अस्माभिः विचार्यते। अप्पाशास्त्री युगं वर्तते, 20 उत्तर ऊनविंशशततमात् वर्षात्
ऊनविंशशततमं वर्षं यावत् ऊनविंशशततमात् वर्षात् आरभ्य विंशत्युत्तर ऊनविंशशतं यावत् 1900 to 1920 इति मन्ये अप्पा शास्त्री युगं वर्तते। अनन्तरं च भट्टमथुरानाथ शास्त्री युगं वर्तते संस्कृतपत्रिकारितायाः। ते महान्तः पत्रकाराः आसन्। संस्कृतरत्नाकरं तैः बहुभ्यः दशकेभ्यः निस्सारितं। तेषां युगं वर्तते 1920 तः अहं मन्ये 40 ऊनविंशशतं यावत् 1940 इति वर्षं यावत्। तदनन्तरं च एतद् युगत्रयम् अनन्तरं रमाकान्तशुक्लवर्यस्य युगः आरभ्यते। अतएव अस्माभिः संस्कृतसाहित्यस्य संस्कृतपत्रिकारितायाः इतिहासे अहम् एतत् प्रस्तावयामि यत् संशोधनं करणीयं। तत्र 4 युगाः सन्ति संस्कृतपत्रकारितायाः इतिहासे। अप्पा शास्त्री युगं, युगशब्दः यस्मिन् कस्मिन्नपि लिङ्गे स्यात्, इदानीं न स्मरामि, बहूनि स्खलनानि मया क्रियन्ते। भट्टमथुरानाथ शास्त्री युगं, वी राघवन युगं तद् मया विस्मृतं। षष्ठ्युत्तर ऊनविंशशतवर्षात् आरभ्य अशीत्युत्तर ऊनविंशशतं यावत् 1960 to 1980 इति वर्षं यावत् वी राघवन युगं वर्तते। संस्कृतप्रतिभायाः कृते यादृशः शिखरः तैः प्रापितः, तेषां युगं वर्तते। अनन्तरं च यः 40 वर्षाणां कालः वर्तते स रमाकान्तशुक्लयुग इति संस्कृतपत्रिकारितायाः युग इति शीर्षकेण अस्माभिः अन्वितः करणीयः इति अहं मन्ये। तेषां काव्ययात्रा यथा अहं जाने 60 वर्षाणि यावत् अविरामं तेषां काव्ययात्रा प्रचलन्ती आसीत्। यतोहि प्रथमा तेषां रचना यदा ते विद्यालये अधीयानाः आसन् तदा 1956 षट्पञ्चाशदुत्तर ऊनविंशशत वर्षे राधाकृष्ण संस्कृत महाविद्यालयस्य हस्तलिखितपत्रिकायां तेषां कालिदासपुराणम् इति कविता 27 पद्येषु गुम्फिता तेषां प्रकाशिता। तावती पुरातनी तेषां काव्ययात्रा 60 वर्ष पुरातनी, अमुं वर्षं यावत् निरन्तरम् अविच्छेदं प्रचलन्ति एतादृशी तेषां काव्ययात्रा आसीत्। भ्रमरचरितं तैः 62 ऊनविंशशततमे वर्षे 1962 तमे वर्षे काव्यं लिखितम्। अनन्तरं च तेषां भाति मे भारतं, भारतजनता कीदृशी रचना, अभिमानधनादीना मलिना भारतजनताहम्। एकैकमपि विशेषणं तत्र तादृशं गुम्फितं। मया कथितं यत् परिकरालङ्कारकविः अयं वर्तते रमाकान्तशुक्लः। परिकरालङ्कारकविः, कश्चित् अलङ्कारः कस्यचित् कवेः विशेषः भवति। उत्प्रेक्षा कालिदासस्य विशेषः भवति, उपमा कालिदासस्य विशेषः भवति। क्वचित् कस्यचित् मेघदूते अर्थान्तरन्यास अलङ्कारस्य वैशिष्ट्यं वर्तते। रमाकान्तशुक्लस्य काव्ये परिकरालङ्कारवैशिष्ट्यं वर्तते। अत्यन्तं साकूतानि साभिप्रायाणि विशेषणानि तैः प्रयुज्यन्ते। एकैकमपि विशेषणं तत्र हीरकवत् जटितं राराजते। भारतजनतायाः यादृशं वर्णनं तैः कृतं, यादृशं तेषां व्यक्तित्वम्, अभिमानधनं, स्वाधीनं, कदापि तत्र केनचिदपि तत्र नमनं कस्यचित् पुरो येन न कृतं, तादृशं भारतजनतायाः व्यक्तित्वं तैः तत्र चित्रितं। स्रग्विणी कवयः ते आसन्। स्रग्विणी छंदसा कृते तैः अभिज्ञानं कश्चित् दापितं। स्रग्विणी की पहचान रमाकांत शुक्ल के द्वारा हुई। केषाञ्चित् दण्डक छन्दो विशेषः भवति, केषाञ्चित् अन्यानि छन्दांसि विशेषाः भवन्ति, केषाञ्चित् राजशेखरस्य शार्दूल विक्रीडितं, कालिदासस्य मन्दाक्रान्ता इति क्षेमेन्द्रेण कस्य कवेः कथं छन्दः विशेषः वर्तते इति विस्तरेण चर्चा कृता। रमाकांत शुक्लस्य स्रग्विणी छन्दः अनुपमं स्वरूपं स्रग्विणी छन्दस्य तदीये काव्ये विलसति। बहूनि काव्यानि तेषां सन्ति। बहवः स्मृतयः कविसम्मेलनेषु यदा यदा तेषां सान्निध्यं प्राप्तं तदा यद्यदनुभूतं तत्सर्वम् अत्र नैव वक्तुं शक्नोमि। वाचां विरामं ददानः। तेषां वन्दना मया अत्यन्तमेव रमणीया वन्दना तेषां मया आदौ प्रस्तोतव्या आसीत्। बह्व्यः रमणीयाः रचनाः तेषां सन्ति।
अकालजलद स्वागतं पयोदते। अकालजलद इति विशेषणं राजशेखरात् तत्र आनीय प्रयुक्तं